श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पत आनश्रम्बन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतो गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। अश्र श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्य परमपुरुषस्य एष रुद्रो देवता परमेषु ते ऋषिः श्रीसाईश्वर स्वामी देवता प्रीत्यर्थे रुद्रापारायणे विनियोगः रुद्रजपाभिषेके विनियोगः रुद्रहोमाख्यं कर्म करिष्ये। ॐ अग्निहोत्रात्मने अंकुशिकाभ्यां नमः। दशपूर्णमासात्मने दर्शनीभ्यां नमः। चातुर्मास्यात्मने मध्यमाभ्यां नमः। निरुदपष्पन्तात्मने अनामिकाभ्यां नमः। ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः। सर्वकृत्वात्मने कनतनकनपुष्टाभ्यां नमः। अग्निहोत्रात्मने हृदयाय नमः। दर्शपूर्णमासात्मने शिरसे स्वाहा। चातुर्मासात्मने शिखायै षट्। निरुदपष्पन्तात्मने कवचाय हुं। ज्योतिष्ठोमात्मने नेत्रत्राय भूषत्। सर्वकृत्वात्मने अस्त्राय कृत्। भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् आपातारणपस्तरान्तपवनब्रह्मादवाभिस्फुरत् ज्योतिस्पातिकरिङ्गमौरिव्रसत्पूर्णेन्दुवान्तामृतयेत् अस्तु करापुरोतमेकमनिशं रुद्रानुवाकान् जपेत् जायेदी पुष्टसिद्धये ध्रुवपदं विप्रो विचिञ्चे जीवम् ब्रह्माददेहादिमर्चावासमाभुजङ्गैः कन्ते काराकतवर्ता कचिता शङ्कराचन्दकोदन्तहस्ताः द्रक्षा रुद्राक्ष भूषा बलः शम्पवा मूर्तिवेदाः रुद्रा श्रीरुद्रसूक्त प्रकृतातिबलाय प्रयच्छन्तु सौख्यं शुद्ध शिप्पतिका शङ्काशं शुद्ध विद्यादायकं शुद्धं पूर्णं चिदानन्दं सदाशिवहं भजे सदाशिवमहं भजे। ॐ शान्ति शान्ति शान्तिः। शञ्च मे मयश्च मे
स्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधाय नातथाय दृष्णवे भार्यामृतथे नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मा वृणक्त विश्वतः अथो यैषुधिस्तवारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो पुरुषाय वेद्यादिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विनेक्षे ग्रत्सेभ्यो ग्रत्सपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विष्णुभेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुरकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः पुरारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृभ्यो दण्डकृभ्यश्च वो नमो नमो मृगयुभ्यश्वरेभ्यश्च वो नमो नमः श्वभ्यश्वबलिभ्यश्च वो नमः नम आध्यादिनीभ्यो विविक्ष्यभ्यश्च वो नमो युगनाभ्यस्त्रगुंहतेभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सवतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातवतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुरकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेना
नागसेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्योरखकारेभ्यश्च वो नमो नमः कुरारेभ्यः कर्णारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निशानेभ्यश्च वो नमो नम ईशकृभ्यो दण्डकृभ्यश्च वो नमो नमो मृगयुभ्यश्वरेभ्यश्च वो नमो नमः श्वभ्यश्वपदेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्तिने च युक्तकेशाय च नमः सहस्राक्षाय च जलधम्बले च नमो गिरिशाय च जिविष्टाय च नमो मीरुष्टमाय चेशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वंशीयसे च नमो वृद्ध्वाय च संवृद्ध्वते च नमो अग्र्याय च प्रथमाय च नम आशवे च जिराय च नम शीघ्रियाय च शीघ्र्याय च नम पूर्व्याय च वस्वम्याय च नम स्रोतस्याय च द्वीभ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च वगल्भाय च नमो जगन्याय च पुत्र्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खण्ड्याय च नमः श्रोक्याय च वस्वान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च श्रथाय च नमः शूराय च ववेन्दते च नमो वर्णिने च मरूथिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो धन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने चेषु धिमते च नमस्तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधम्बने च नमः तृप्त्याय च पथ्याय च नमः काव्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाभ्याय च वैशन्ताय च नमः कोप्याय च वत्याय च नमो पर्स्याय च व्रस्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्र्याय च दव्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमश्चन्द्राय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो रन्ध्रे च हरीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमश्चम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः कीर्त्याय च कूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च तरणाय च नमः आधार्याय च राड्याय च नमः शश्व्याय च भेन्याय च नमः सिकत्याय च प्रभाग्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिराय च क्षयनाय च नमः कवर्तिने च पुरस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तप्याय च गेह्याय च नमः काव्याय च गह्वरेष्ठाय च नमो प्रदयाय च निवेश्याय च नमः सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोक्याय च लक्ष्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्ण्याय च पर्णशक्त्याय च नमो पग्रमाणाय च विक्रते च नम आखिरते च प्रखिरते च नमो वक्रिकेभ्यो देवानागुं हृतयेभ्यो नमो विक्षीणकेभ्यो नमो विचिङ्बक्ष्येभ्यो नम आनिर्हतेभ्यो नम आनिवर्गेभ्यः दुराभे अन्धसस्वभे दरिद्रन्नीललोहिता येषाम् पुरुषाणामेषाम् पशूनाम् माभेर्मारोमो येषाम् किञ्चनामधो या ते रुद्रशिवा ततो शिवा विश्वाह भेषजी शिवा रुद्रसितभेषजी दगानो मृतजीवसे इमानो रुद्राय तपसे कपर्ण्ये क्षत्रीराय प्रभरामहे मठम् यथा नश्यमसद्रिपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृदानो रुद्रोदनो वयस्कृते क्षयद्वीराय नमसा धीमते यच्छञ्चयोश्च मधुराय छेदिता तस्या मतरुद्रप्रणीतो
मानो महान्तमितमानो अर्धहं मान उक्षं तमितमान उक्षितम् मानो बधेः पितरं मोतमातरं क्रियामानस्तमभोरुद्ररीरिषः मानस्तु केतनये मान आयुष्मानो गोष्मानो अश्वेषुरीरिषः वीरां मानो रुद्रभामितो वधेरविष्मन्तो नमसा विधीमते आरात्ते गोघ्न उतपोर्शक्ने क्षयद्वीराय सुन्दमस्मेते अस्तु रक्षा च नो अजिदेव भ्रूता च नः शर्म यच्छद्विपर्हाः स्तुहि श्रुतं गत्तसदङ्गमानं वृकं न भीममहन्नमुग्रं मृदाचरित्रे रुद्रस्तपानो अन्यन्ते अस्मन्यवन्तु सेनाः परिणो रुद्रश्च हेतर्वृनक्तपरिध्वेचश्चतुर्मतिरघायोः अपस्थिरमघवभ्यस्तनस्मेतस्तोकाय तनया मीदुष्टम शिवतम शिवो न सुमना भव परमे वृक्ष आयुधं निदाय कृत्यं प्रसाद आचरपिनाकं विप्रथागहि विगिरितविरोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुण्हेतयोनिमस्मन्युपवन्तु ताः सहस्राणि सहस्रधाराः भोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाग्रधी सहस्राणि सहस्रशोके रुद्रादिभूम्याम् तेषागं सहस्रयोचने वधं वानितमसे अस्मि महत्यर्नवेऽन्तरिक्षे बपादि नीरक्रीवासिति कण्ठा शर्वा अधाक्षमाचराः नीरक्रीवासिति कण्ठादिवगं रुद्रा उपश्रिताः ये वृक्षे सस्मिञ्चरा नीरग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कवर्तिनः ये अन्येषु विविच्चन्ति पातेषु विपतो जनान् ये पथां प्रतिरक्ष ऐरभृदाय विवः ये तीर्थानि प्रचरन् निष्पावन्तो निशङ्किनः ವಿಶ್ವ ಪ್ಲಸ್ ಜನಹಿತಕ್ಕಿದು ಜ್ಞಾನದ ಜಾಲ.